त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाकैर्बिल्वपत्रैश्च अच्छिदैः कोमलैः शुभैः तव पूजं करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्वपत्रैश्च स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् कालग्रामेषु विप्रेषु तटाकेवनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पणम् एकञ्च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादेव्यैश्च पूजार्थम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या एकबिल्वं शिवार्पणम् उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् बिल्वाष्टकं सम्पूर्णम्।